स्वस्ति हरिष्टनेमि सतनं बृहस्पतिर्दीर्घायो मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं मुण्डकाक्षो मङ्गलाय तनो हरि। बोले किश्वर माई की। ॐ श्रीगन्धे गन्धार्गन्धं सुमनोहरं लेपनं सुरसीद चन्दनं प्रतिगृहतां चन्दनानुलेपनं समर्पयामि। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो मङ्गलाय तनो। थोड़ा थोड़ा चावल। ॐ अक्षत्य श्रेष्ठकुङ्कुमाङ्गदा सुशोभिता मया निविद्या भक्तन ग्रहणं परमेश्वराक्षतां च समर्पयामि। हाँ, चलिए, अब पैर लेकर लीजिए, जो बचे हैं वो। मैं ऊपर में कर देती। दे दे। भगवान लेकर रखा है ये पन्ना, पन्ना, ओ पन्ना, पन्ना।